नमस्कारः, स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृत वार्ता प्रसारणे। अहमस्मि पतञ्जलि कुमारो भाटिया। सम्प्रति अद्यतन वार्ताः। प्रधानमन्त्री डॉ मनमोहन सिंहः पञ्चदिवसीयाम् अमेरिका यात्रां सम्पाद्य संयुक्त राष्ट्र संघस्य 66वें अधिवेशने च सहभागित्वं निरूह्य यो नवदिल्लीं प्रत्यागतः। स्वदेशं प्रत्यागच्छन् विशेष विमाने पत्रकारैः सह भाषमाणः प्रधानमन्त्री प्रावोचत् यत् गृहमन्त्रिणी पी चिदम्बरम् महाभागे तस्य पूर्ण विश्वासोऽस्ति, न च तस्य मन्त्रिमण्डले भेदलेशोऽपि विद्यते। तेनोक्तं यत् विपक्षस्तावत् देशस्य राजनीतौ अस्थैर्यं जनयित्वा कालात् प्रागेव निर्वाचनानि कारयितुम् अभिलषति, परमसौ स्वीय कार्यकालं पूर्णतां नेष्यति। दिल्ल्याः दरियागंजे पुरातने चांदनी महल क्षेत्रे एकस्य त्रिभूमिकस्य भवनस्य निपतन कारणात् अष्टौ जनाः कालग्रासी भूताः, प्रायशः 53 जनाश्च व्रणिताः भूताः इति सूच्यते। राष्ट्रियापदा प्रबंधन गुल्मेन दिल्ल्याः आरक्षिबल अग्निशमन विभागयोश्च दलाभ्याम् सत्वरं तत् स्थानं सम्प्राप्य सहाय्य सुरक्षाभियानं प्रवर्त्यते। 2G स्पेक्ट्रम वञ्चनाकाण्डे अन्वीक्षणरतया संसदीय समित्या वित्त सचिवम् आर.एस. गुजरालम्, आर्थिक विषयाणाञ्च सचिवम् आर.गोपालन् महाभागञ्च अन्वीक्षणार्थम् आकारयितुं निर्णीतम्। 2G स्पेक्ट्रम विषये मार्च मासे 25 दिनाङ्कीयं टिप्पणपत्रं समितेः पुरतः किमर्थं नैव प्रस्तुतम् इति एताभ्याम् अधिकारिभ्याम् प्रक्ष्यते। इतः वर्षत्रय पूर्वं मत प्राप्ते धन प्रदान प्रकरणे दिल्ल्याः एकेन न्यायालयेन विगत दिवसे भारतीय जनता पार्टीति दलस्य नेतुः लालकृष्ण आडवाणी महाभागस्य सहयोगिनः सुधीन्द्र कुलकर्णी महाभागस्य याचिकाम् अस्वीकृत्य तस्य 5 दिवसीय न्यायिक निग्रहणे प्रेषणस्य आदेशः प्रदत्तः। प्रकरणेऽस्मिन् सुधीन्द्र कुलकर्णी तावत् 6 आरोपी अस्ति। अस्मिन् प्रकरणे अखिल भारतीय आयुर्विज्ञान संस्थाने उपचर्यमाणस्य राज्यसभा सांसदस्य अन्तरिम प्रत्याभूति मुक्त्यवधि अद्य यावत् वर्धितः। पामोलिन इति तैलस्य आयातकाण्डे मुख्यमन्त्रिणः ओमन चाण्डी महोदयस्य भूमिकायाः अन्वीक्षणाय प्रदत्तः अवर न्यायालयीयादेशः केरल उच्च न्यायालयेन अवरुद्धः। विगत शताब्दे 92वें वर्षे संजातस्य अस्य काण्डस्य समये चाण्डी महोदयः करुणाकर मन्त्रिमण्डले वित्तमन्त्री आसीत्। अस्य प्रकरणस्य आगामिवादश्रवणम् आगामिनि मासे 17 दिनाङ्के भविता। दूरसंचार विपणन समवायेभ्यः चल दूरभाषस्य उपभोक्तृन् प्रति अवांछित मुखर सन्देश प्रेषणात् रक्षणार्थं ट्राई इति दूरसंचार नियामक प्राधिकरणस्य संस्तुति स्वीकृत्य यः प्रभृति अवांछित सन्देशः अवरुद्धः। अनेन सहैव प्रतिदिनं कोऽपि SMS इति शताधिक लिखित सन्देशानपि प्रेषितुं नैव शक्यते। चीनदेशे शंघाई नगरे विगत दिवसे अतिगतिमत्योः द्वयोः मेट्रो रेल सेवयोर्मध्ये पारस्परिक संघट्ट कारणात् दुरापन्नायां दुर्घटनायां 60+ यात्रिणो व्रणिताः। व्रणितेषु कतिपयानां दशा चिन्ताकरी वर्तते। सिग्नल इति संकेतक प्रणाल्यां त्रुटि कारणात् दुर्घटनेयं दुरापन्ना। इतः मासद्वय पूर्वमपि तद्देशे संकेतक प्रणाल्यां त्रुटि कारणात् एतादृशी एव दुर्घटना समजायत। तदा च 40 लोकाः कालग्रासी भूताः आसन्। किञ्चित् कालपूर्वम् अफगानिस्तान देशस्य प्राक्तन राष्ट्रपतेः बुरहानुद्दीन रब्बानी इत्यस्य दुरापन्न हत्यायाः अन्वीक्षणम् अध्यतयन्तः प्रभूतमात्रिकाः तद्देशीयाः नागरिकाः काबुलनगर्यां प्रदर्शनम् अन्वतिष्ठन्। तालिबानस्य शान्तिदूतत्वं छद्मरूपेण घोषयन् कश्चन आत्मघाती स्वीयोष्णीषे संस्थापित विस्फोटकेन मंगलवासरे अफगानिस्तान शान्ति परिषदः अध्यक्षं रब्बानी महाभागं व्यापादितवान्। अत्रान्तरे अफगानिस्तान देशस्य प्राक्तन गुप्तचराध्यक्षेण अमरुल सालेह महाभागेन समाकारितं यत् प्रशासनेन तालिबानं विरुद्ध कठोरोपायाः प्रवर्तनीयाः।
विश्व मुष्टि स्पर्धासु द्वितीय दिवसे भारतीय मुष्टिकेन सुरंजय सिंहेन द्विपंचाशत किलोग्राम भार वर्गे स्वीय विजयाभियानं प्रवर्तितम्। प्रथम चक्रीय स्वीय द्वन्द्वे तेन हंगरी देशस्य जोल्ट दोब्रादी अष्टौ अंकान विरुद्ध अष्टविंशतिभिः अंकैः प्राबल्येन दर्शितः। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृत वार्ता प्रसारणमेतत्। श्वः नूतनः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मंगलम्।